हरिः ओम्। अथ कुशकण्डिका। अग्नेर्दक्षिणतो ब्रह्मासनमास्तरणम् तत्र ब्रह्मोपवेशनम् अस्मिन् कर्मणि त्वं ब्रह्मा भव भवामि उत्तरतः प्रणीतासनम् प्रणीता प्रणयनम् वारुणोदकेनापूर्य समभूमौ निधाय आलभ्य प्रणीतोत्तरतोऽग्नेः स्थापनम् बर्हिषा त्रिभिस्त्रिभिः दर्भैः परिस्तरणम् इतरथा वृत्तिः अर्थवत्पात्रासादनम् पवित्रच्छेदनार्थे दर्भास्त्रयः पवित्रे द्वे प्रोक्षणी पात्रम् आज्यस्थाली चरुस्थाली सम्मार्गकुशाः पञ्च उपयमनकुशाः सप्त समिधस्तिस्रः सृक् स्रुवः आज्यम् तण्डुलाः पूर्णपात्रम् वरो वा एतानासाद्य द्वयोरुपरि त्रीणि निधाय द्वयोर्मूलेन द्वौ प्रदक्षिणीकृत्य एकीकृत्य अनामिकाङ्गुष्ठेन छेदयेत द्वे ग्राह्ये त्रीणि उत्तरतः क्षिपेत पात्रान्तरेण प्रोक्षणी पात्रे प्रणीतोदकमासिच्च प्रथमः द्वितीयः तृतीयः चतुर्थः पवित्राभ्याम् उत्पवनम् दक्षिणेनोद्दिङ्गनम् ताभिस्तासां प्रोक्षणम् आज्यस्थाल्याः प्रोक्षणम् चरुस्थाल्याः प्रोक्षणम् सम्मार्गकुशाः प्रोक्षणम् उपयमनकुशाः प्रोक्षणम् समिधाः प्रोक्षणम् स्रुवस्य प्रोक्षणम् आज्यस्य प्रोक्षणम् तण्डुलानां प्रोक्षणम् पूर्णपात्रस्य प्रोक्षणम् असञ्चरे प्रोक्षणीनां निधाय आज्यस्थाल्याम् आज्यनिर्वापः दक्षिणतः आज्याधिश्रयणम् चरोरधिश्रयणम् ज्वलतोल्मुकेन पर्यग्नीकरणम् इतरथा वृत्तिः अर्धश्रितेः स्रुवस्य प्रतपनम् सम्मार्गकुशैः स्रुवस्य सम्मार्जनम् अग्रैरग्रम् मूलैर्मूलम् प्रणीतोदकेन अभ्युक्षणम् पुनः प्रतपनम् देशे निधानम् सम्मार्गकुशान् अग्नौ प्रक्षेपः आज्योद्वासनम् चरोरुद्वासनम् पवित्राभ्याम् आज्योत्पवनम् आवेक्षणम् अपद्रव्यनिरसनम् प्रोक्षण्याः प्रत्युत्पवनम् उपयमनकुशान् आदाय तिष्ठन्
समिधोऽभ्यादाय प्रोक्षण्युदक शेषेण स पवित्रहस्तेन अग्नेः ईशानकोणादारभ्य ईशानकोणपर्यन्तं प्रदक्षिणवत् पर्युक्षणं हस्तस्य इतरथावृत्तिः पवित्रयोः प्रणीतासु निधानं दक्षिणजान्वाच्च जुहोति तत्र आघारौ आज्यभागौ स्रुवेण होमः।